आदेश। ऐं ह्रीं महामहाचिरकालभैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। नमो हनुमन्त बलवन्त माता अंजनी पुत्र हल हलंतावो चढत जावो गडकिल्ला होरंतावो लंका जाल बाल भस्म करी आवोले लाओ लंगुर गे लटपाजे सुमरते पटकाको चंदी चंद्रावली भवानी मिलगावे मंगलचार जिते राम लक्ष्मण हनुमान जी आवो तुम आवो सात पान का बिड़ा चाबत मस्तक सिंदूर चढ़ावो आवो मंदोदरी के सिंहासन रुलता आवो जहाँ आवो हनुमान माया जागते नरसिंह माया आगे मेरो किल्ली लाया ऊपर हनुमंत गाजे दुर्जन को डार दुष्ट को मार संहार राजा। हमारे सतगुरु के बालक मेरी भक्ति गुरु के शक्ति पुरो मंत्र ईश्वरो वाचा। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। आदेश। ऐं ह्रीं महामहाचिरकालभैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। नमो हनुमन्त बलवन्त माता अंजनी पुत्र हल हलंतावो चढत जावो गडकिल्ला होरंतावो लंका जाल बाल भस्म करी आवोले लाओ लंगुर गे लटपाजे सुमरते पटकाको चंदी चंद्रावली भवानी मिलगावे मंगलचार जिते राम लक्ष्मण हनुमान जी आवो तुम आवो सात पान का बिड़ा चाबत मस्तक सिंदूर चढ़ावो आवो मंदोदरी के सिंहासन रुलता आवो जहाँ आवो हनुमान माया जागते नरसिंह माया आगे मेरो किल्ली लाया ऊपर हनुमंत गाजे दुर्जन को डार दुष्ट को मार संहार राजा। हमारे सतगुरु के बालक मेरी भक्ति गुरु के शक्ति पुरो मंत्र ईश्वरो वाचा। ऐं ह्रीं महामहाचिरकालभैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। आदेश। ऐं ह्रीं महामहाचिरकालभैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। नमो हनुमन्त बलवन्त माता अंजनी पुत्र हल हलंतावो चढत जावो गडकिल्ला होरंतावो लंका जाल बाल भस्म करी। आवोले लाओ लंगुर गे लटपाजे सुमरते। पटका को चंदी चंद्रावली भवानी मिल गावे मंगल चारजते। राम लक्ष्मण हनुमान जी आवो तुम आवो सात पान का बीड़ा। चावत मस्तक सिंदूर चढ़ावो आवो मंदोदरी के सिंहासन रुलता। आवो जहाँ आवो हनुमान माया जागते नरसिंह माया। आगे मेरो किल्ली लाया ऊपर हनुमंत गाजे। दुर्जन को डार दुष्ट को मार संहार राजा। हमारे सतगुरु के बालक मेरी भक्ति गुरु के शक्ति। पुरो मंत्र ईश्वरो वाचा। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश आदेश। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। नमो हनुमंत बलवंत माता अंजनी पुत्र हल हलंतावो। चढ़त जावो गढ़किल्ला होरंतावो। लंका जाल बाल भस्म करी आवोले लाओ लंगुर गे लटपाजे सुमरते। पटका को चंदी चंद्रावली भवानी मिल गावे मंगल चारजते। राम लक्ष्मण हनुमान जी आवो तुम आवो सात पान का बीड़ा। चावत मस्तक सिंदूर चढ़ावो आवो मंदोदरी के सिंहासन रुलता। आवो जहाँ आवो हनुमान माया जागते नरसिंह माया। आगे मेरो किल्ली लाया ऊपर हनुमंत गाजे। दुर्जन को डार दुष्ट को मार संहार राजा। हमारे सतगुरु के बालक मेरी भक्ति गुरु के शक्ति। पुरो मंत्र ईश्वरो वाचा। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश आदेश। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। नमो हनुमंत बलवंत माता अंजनी पुत्र हल हलंतावो। चढ़त जावो गढ़किल्ला होरंतावो। लंका जाल बाल भस्म करी आवोले लाओ लंगुर गे लटपाजे सुमरते। पटका को चंदी चंद्रावली भवानी मिल गावे मंगल चारजते। राम लक्ष्मण हनुमान जी आवो तुम आवो सात पान का बीड़ा। चावत मस्तक सिंदूर चढ़ावो आवो मंदोदरी के सिंहासन रुलता। आवो जहाँ आवो हनुमान माया जागते नरसिंह माया। आगे मेरो किल्ली लाया ऊपर हनुमंत गाजे। दुर्जन को डार दुष्ट को मार संहार राजा। हमारे सतगुरु, हमारे सतगुरु के बालक मेरी भक्ति गुरु की शक्ति। पुरो मंत्र ईश्वरो वाचा। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश आदेश। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। नमो हनुमन्त बलवन्त माता अंजनी पुत्र हल हलनंतावो चढ़त जावो गढ़किल्ला होरंतावो लंका जाल बाल भस्म करी आवोले लाओ लंगुर गे लटपाजे सुमरते पटका को चंदी चंद्रावली भवानी मिल गावे मंगल चार जिते। राम लक्ष्मण हनुमान जी आवो तुम आवो सात पान का बीड़ा चाबत मस्तक सिंदूर चढ़ावो। आवो मंदोदरी के सिंहासन रुलता आवो जहाँ आवो हनुमान माया जागते नरसिंह माया। आगे मेरो किल्ली लाया ऊपर हनुमंत गाजे दुर्जन को डार दुष्ट को मार संहार राजा। हमारे सतगुरु, हमारे सतगुरु के बालक मेरी भक्ति गुरु के शक्ति। पुरो मंत्र ईश्वरो वाचा। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश आदेश। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। नमो हनुमन्त बलवन्त माता अंजनी पुत्र हल हलनंतावो चढ़त जावो गढ़किल्ला होरंतावो लंका जाल बाल भस्म करी आवोले लाओ लंगुर गे लटपाजे सुमरते पटका को चंदी चंद्रावली भवानी मिल गावे मंगल चार जिते। राम लक्ष्मण हनुमान जी आवो तुम आवो सात पान का बीड़ा चाबत मस्तक सिंदूर चढ़ावो। आवो मंदोदरी के सिंहासन रुलता आवो जहाँ आवो हनुमान माया जागते नरसिंह माया। आगे मेरो किल्ली लाया ऊपर हनुमंत गाजे दुर्जन को डार दुष्ट को मार संहार राजा। हमारे सतगुरु, हमारे सतगुरु के बालक मेरी भक्ति गुरु के शक्ति। पुरो मंत्र ईश्वरो वाचा। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश आदेश। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय। मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। नमो हनुमन्त बलवन्त माता अंजनी पुत्र हल हलंतावो चढ़त जावो गढ़किल्ला होरंतावो लंका जाल बाल भस्म करी आवोले लाओ लंगुर गे लटपाजे सुमरते पटका को चंदी चंद्रावली भवानी मिलगावे मंगल चारजते राम लक्ष्मण हनुमान जी आवो तुम आवो सात पान का बीड़ा चाबत मस्तक सिंदूर चढ़ावो आवो मंदोदरी के सिंहासन रुलता आवो जहाँ आवो हनुमान माया जागते नरसिंह माया आगे मेरो किल्ली लाया ऊपर हनुमंत गाजे दुर्जन को डार दुष्ट को मार संहार राजा। हमारे सतगुरु हमारे सतगुरु के बालक मेरी भक्ति गुरु के शक्ति पुरो मंत्र ईश्वरो वाचा। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। आदेश। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। नमो हनुमन्त बलवन्त माता अंजनी पुत्र हल हलंतावो चढ़त जावो गढ़किल्ला होरंतावो लंका जाल बाल भस्म करी आवोले लाओ लंगुर गे लटपाजे सुमरते पटका को चंदी चंद्रावली भवानी मिलगावे मंगल चारजते राम लक्ष्मण हनुमान जी आवो तुम आवो सात पान का बीड़ा चाबत मस्तक सिंदूर चढ़ावो आवो मंदोदरी के सिंहासन रुलता आवो जहाँ आवो हनुमान माया जागते नरसिंह माया आगे मेरो किल्ली लाया ऊपर हनुमंत गाजे दुर्जन को डार दुष्ट को मार संहार राजा। हमारे सतगुरु के बालक मेरी भक्ति गुरु के शक्ति पुरो मंत्र ईश्वरो वाचा। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। आदेश। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश। नमो हनुमन्त बलवन्त माता अंजनी पुत्र हल हलंतावो चढ़त जावो गढ़किल्ला होरंतावो लंका जाल बाल भस्म करी आवोले लाओ लंगुर गे लटपाजे सुमरते पटका को चंदी चंद्रावली। भवानी मिलगावे मंगलचारजिते। राम लक्ष्मण हनुमान जी आवो, तुम आवो सात पान का बीड़ा। चाबत मस्तक सिंदूर चढ़ावो, आवो मंदोदरी के सिंहासन रुलता। आवो जहाँ आवो हनुमान माया, जागते नरसिंह माया। आगे मेरो किल्ली लाया, ऊपर हनुमंत गाजे। दुर्जन को डार दुष्ट को मार संहार राजा। हमारे सतगुरु के बालक मेरी भक्ति गुरु की शक्ति। पुरो मंत्र ईश्वरो वाचा। ऐं ह्रीं महामहाचिरकाल भैरवाय ज्वालाक्ताय मम शत्रु दह दह हन हन पच पच उन्मूलय उन्मूलय ह्रीं ह्रीं हुं फट् स्वाहा। ॐ चाण्डालिनी कामाख्यावासिनी वनदुर्गे क्लीं क्लीं ठः स्वाहा। आदेश।